नीलाम्बुश्यामलकोमलां सीतास्मारोपित्वामभागं पाणो महासायकचारुचापं नमामि रामं रघुवंशनाथम्। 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 नीलाम्बुश्यामलकोमलां सीतास्मारोपित्वामभागं
पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं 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 पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं
पाणो महासायकचारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायकचारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायकचारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायकचारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायकचारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायकचारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायकचारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायकचारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायकचारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायकचारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायकचारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायकचारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायकचारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायकचारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायकचारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायकचारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं
पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं
पाणो महासायकचारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायकचारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायकचारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायकचारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायकचारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायकचारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायकचारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायकचारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायकचारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायकचारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायकचारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायकचारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायकचारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायकचारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायकचारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायकचारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं
पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं
पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं
पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं
पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं
पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं
पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं
पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं
पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम् नीलाम्बुश्यामलकोमलां सीतासमारोपितवामभागं पाणो महासायक चारुचापं नमामि रामं रघुवंशनाथम्